हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 18 दिनम्। इदानीं वयं कानिचन उदाहरणानि वयं पश्यामः इको एनचि इत्यस्य। अत्र दधि प्लस् अत्र इत्यत्र दत् प्लस् इकारः प्लस् अकारः प्लस् त्र एवं तत्र विभागः कर्तुं शक्यते। तत्र इकारः अच् वर्णे परे, अत्र इक्वर्णः अच् वर्णे परे अस्ति। पुनः उभयोः मध्ये संहिता अपि अस्ति। अतः अच् वर्णे परे तदपि साधितं, संहिता अपि अस्ति। अतः इक् वर्णस्य स्थाने एन् वर्णः आदेशः भवति। स्थाने अन्तरतमः इत्यनेन यकारः तत्र आदेशः भवति। अतः दत् प्लस् या प्लस् आ प्लस् त्र एवं तत्र स्थितिः। पुनः तत्र योजने दध्यत्र एवं रूपं सिद्ध्यति। अत्र एतत्तु दिस् इस् वेरी सिम्पल थिंग, वी हैव ऑलरेडी सीन इन द previous courses. If you already studied sandhi, it's a very basic sandhi we try to apply here, but there is lot of things there are lot of things they happen behind the scenes, and that's what we are seeing here, like antaratama and iko enachi and sashti sthane yoga tasmin iti nirdishta purvasya samhitayam. So a lot of sutrams they apply, they come here to make ikara to yakara. तद्वत् एव अग्रे नदी प्लस उपरि इत्यत्रापि नद् प्लस ईकारः प्लस उकारः प्लस परि। पुनः ईकारस्य एकारादेशः, अत्र ईकारः यद्यपि दीर्घवर्णः भवति तथापि तत् स्थानं तालु वर्तते। अतः तालुवर्णः यकारः एव तत्र आदेशः भवति। अतः नद्युपरि एवं रूपं भवति। नदी प्लस उपरि नद्युपरि, दधि प्लस अत्र दध्यत्र। पुनः अन्यत् उदाहरणं मधु प्लस इति। तत्र पुनः उकार इकारयोः संहिता। अतः उकारस्य स्थाने वकारादेशः, यतः उकारस्य ओष्ठस्थानं वकारस्य अपि ओष्ठस्थानम्। अतः उकारस्य वकारादेशः, उकारस्य वकारादेशे कृते मध्विति एवं रूपं भवति। तद्वत् एव वधू प्लस आदेशः इत्यत्रापि ऊकार आकारयोः संहितायाम् ऊकारस्य वकारादेशे कृते वध्वादेशः एवं रूपं, वध्वादेशः इति रूपं तत्र भवति। सो एवमेव तत्र अन्ये वर्णाः ये सन्ति तेषामपि एतादृशी एव भवति प्रक्रिया। अत्र यद्यपि 18 वर्णाः सन्ति तेषां सर्वेषामपि एतादृशी एव प्रक्रिया भवति इकारस्य उकारस्य। तद्वत् एव ऋकारस्य उदाहरणमेकं पश्यामः। तत्र पितृ प्लस इच्छा। तत्र ऋकारयोः मध्ये संहिता वर्तते। अतः ऋकारस्य रेफादेशे कृते पितृच्छा इति रूपम्। अत्र पितृच्छा, पितृ प्लस इच्छा पितृच्छा। पुनः ऋकारस्य अत्र ऋ प्लस अस्य, अत्र ऋकारयोः संहितायां ऋकारस्य रेफादेशे कृते रस्य इति रूपम्। अतः पितृ प्लस इच्छा पितृच्छा, ऋ प्लस अस्य रस्य। तद्वत् एव लकारस्य एकम् उदाहरणं पश्यामः। लु प्लस आकृतिः। तत्र लकार आकारयोः मध्ये संहितायां तत्र लकारस्य लकारादेशे कृते लाकृतिः इति रूपम्। इदानीं यत्र अवगम्यते इति मन्ये। अस्तु, इदानीं इतोपि किञ्चित् मया अत्र वक्तव्यमस्ति। अत्र मधु इति स्वीकुर्मः चेत् अत्र संहितायां विषये एव अत्र एषः नियमः प्रवर्तते। अत्र यणादेशनियमः इत्युक्ते यत्र संहिता
यत्र संहितया वयं वक्तुम् इच्छामः तदानीमेव उकारस्य वकारादेशः भवति. कुत्र संहिता भवति कुत्र संहिता न भवति वयं पूर्वं दृष्टवन्तः. धातुपसर्गयोः तथा समासे एकपदे तत्र सर्वत्र संहिता भवति. अत्र पश्यन्तु मधु प्लस् इति इत्यत्र कीदृशसंहिता तत्र भवति. अत्र एकपदं वा एकपदं नास्ति. धातुपसर्गयोजनं वा तदपि नास्ति. अत्र समासः वर्तते वा तदपि नास्ति. अतः अत्र विद्यमानः संहिता विवक्षा भवति. यदि वक्ता संहितया वक्तुम् इच्छति तदानीं तत्र संहिता भवति. तेन इकारस्य उकारस्य वकारादेशः भवति. अतः मध्विति इति भवति. यदि वक्ता संहितया वक्तुं न इच्छति पृथक् वाक्यं वक्तुम् इच्छति मधु इत्युक्ते अथवा मधु इति सः वदति तथा प्रयोगं करोति चेत् मधु इति प्रयोगं करोति चेत् पृथक् पृथक् प्रयोगं करोति चेत् तत्र संहिता न भवति. तदानीम् अयं नियमः न प्रवर्तते. तत्र मधु प्लस् इति मधु स्पेस् इति तथैव भवति. यदा वक्ता संहितया वक्तुम् इच्छति तदानीं मध्विति इति रूपम्. So you cannot make an intermediate step as an available. What I want to say is that you cannot make an intermediate step as a valid final form. You cannot say madhu plus iti without a space. You cannot write together and present it. You cannot say madhu iti. You cannot say that way. Either you should complete the complete prakriya, then use the final form, or use the form before samhita. That is madhu plus iti. That is one thing. अत्र इतोपि एकः विषयः वर्तते. सो विल् टेक् 2 more minutes and I will close that. सर्वदा पूर्वत्र वयं दृष्टवन्तः षष्ठीस्थाने योग इत्यत्र स्थाने इत्यस्य कः अर्थः इति चेत् प्रसङ्गे सति इति वयं अर्थं स्वीकृतवन्तः. स्मरन्ति इति मन्ये. तद्वदेव पूर्वमपि वयं दृष्टवन्तः स्थाने अन्तरतमः इत्यत्र षष्ठीस्थाने योग इत्यस्मात् सूत्रात् स्थाने इति पदम् अनुवर्तते. तस्य स्थाने पदस्य कः अर्थः इति चेत् पुनः प्रसङ्गे सति षष्ठीप्रसङ्गे इति वयं स्वीकृतवन्तः. स्मरन्ति इति मन्ये. अतः प्रसङ्गशब्दः भवति यत्र यत्र षष्ठिः अनिर्धारितषष्ठिः भवति तत्र स्थाने योगः भवति. तदानीम् अर्थः कथं स्वीकरणीयः? प्रसङ्गे सति इति अर्थः स्वीकरणीयः. इदानीं किञ्चित् तत्र चिन्तनं कुर्मः. प्रसङ्गे सति नाम किम्? अस्तु, अत्र शास्त्रे किं कीदृशम् अत्र कार्यं क्रियते इति चेत् यत्र यत्र आदेशः भवति आदेशः स्थानिनः प्रसङ्गे भवति इत्येव ज्ञातव्यम्. So always adesha comes at the prasanga of sthani. So now what is the meaning of prasanga here? Iti chet atra ukarasya sthane vakaraha bhavati. Yada ukaraha bhavitavyaha asit tadanim ukarasya sthane vakaraha bhavaniyaha. Iti chet kaha arthaha? Ukaraha sthane naiva bhavati iti arthaha. So ukara can never come first, then the adesha goes and removes ukara and doesn't go and sit there. So ukaraha prathamam bhavati, tatha param ukarasya nishkasanam bhavati, tatha param vakaraha agacchati. Tadrishi prakriya atra shastre nasti. Shastre ka prakriya vartate? Yada ukaraha bhavitavyaha bhavati tadanim ukaraha na bhavati. Sakshat vakaraha eva tatra bhavati iti आशयः. अतः एव उकारस्य प्रसङ्गे अथवा स्थानिनः प्रसङ्गे इति वदामः चेत् स्थानि इतोपि स्थानि न आगतः स्थानि न आगच्छति. ततः तदपेक्षया साक्षात् आदेशः एव तत्र भवति इति तत्र अर्थः. सो दिस् इस् वेरी इम्पार्टेण्ट्. सो यद्यपि वयं प्रक्रियायां वयम् उकारं वयं स्थापयामः, यद्यपि मधु इति प्लस् इत्यत्र उकारः भवति, साक्षात् शास्त्रे प्रक्रियायां सः उकारः नैव भवति. See, this place will always be empty. Madh plus ukara plus ikara. The ukara's place will be always empty
and directly vakara goes and fills that place. So that's the prakriya happens. That's why it is always said prasange sati, ukarasya prasange sati itukte ukare bhavitavye sati vakaraha bhavitavyaha bhavaniyaha iti artha. So this is very for beginners it may be little kind of unwanted thing, but this is important to know because in the later stages it really helps. So पुनः अहम् एकवारं वदामि. उकारस्य स्थाने वकारः आदेशः भवति चेत् आदेशः शत्रुवत् कार्यं करोति वयं दृष्टवन्तः, अतः उकारस्य निष्कासनं करोति तत्र वकारः तिष्ठति इति अर्थं वयं सामान्यतया अवगच्छामः, परन्तु शास्त्रे तादृशः अर्थः न स्वीक्रियते. उकारः यदा यत्र भवितुम् अर्हति तत्र उकारः नैव भवति, तत् स्थानं रिक्तमेव भवति, तत् स्थाने वकारः अन्ते आगच्छति इत्येव तत्र प्रक्रिया भवति. सो एषा प्रक्रिया सामान्यतया अस्माकं लोकव्यवहारे अपि दृश्यते. किमर्थम् इत्यपि वयं अद्य ज्ञास्यामः. एकं चिन्तयन्तु, इदानीं भवन्तः उपाहारगृहं गच्छन्ति इति चिन्तयन्तु. अहम् एतद् बहुवारं दृष्टवान्, अतः एतदेव उदाहरणम् अहं वदामि. उपाहारगृहं गच्छामः, तत्र एकां भोजनस्थालिकां वयं इच्छामः, अतः धनं दत्त्वा भोजनस्थालिकां पृच्छामः. सो भोजनस्थालिका इस् मील् प्लेट् मील्स् वाट् एवर् इट् इस् पृच्छामः. तत्र किं भवति, कीदृश व्यवहारः तत्र भवति चेत् तत्र स्थालिका भवति, स्थालिकायां तत्ते लघु लघु पात्राणि क्वथिताय, साराय तथा तक्राय एवं लघु लघु पात्राणि स्थालिकायां दत्त्वा तत्र पात्रेषु क्वथितं पूरयित्वा, सारं पूरयित्वा, मधुरं पूरयित्वा, तक्रं पूरयित्वा अन्ते अन्नं स्थापयित्वा ते तस्याः स्थालिकायाः वितरणं कुर्वन्ति. इदानीं तत्र विशिष्टाः सूचनाः अपि तत्र भवितुम् अर्हन्ति. यथा कश्चन आगत्य मम कृते तत्र मधुरं न आवश्यकं, तदपेक्षया पूरिकाम् एकां ददातु इति प्रायशः सः वदेत्. सो यू मे आस्क् इन्स्टेड् आफ् मधुरं गिव् मी पूरिका. सो तदानीं किं भवति, वितारकः किं करोति, सर्वं स्थापयति. मधुरं स्थापयति, क्वथितं स्थापयति, सारं स्थापयति, अन्नं स्थापयति, सर्वं स्थापयति, परन्तु मधुरं न स्थापयति. मधुरस्य स्थानं रिक्तमेव भवति. स्थालिकां पार्श्वे स्थापयित्वा सः अन्तः गत्वा पूरिकाम् आनीय तस्मिन् रिक्तस्थाने पूरिकां स्थापयित्वा स्थालिकायाः वितरणं करोति. So he keeps the place of the madhuram empty and goes inside and brings the purika and places in the empty place and gives the plate out. So इयं प्रक्रिया किमर्थम् अत्र अनुसरणीया इति चेत् इदानीं चिन्तयन्तु, यदि सः तस्मिन् स्थाने यदि मधुरं स्थापयित्वा सः प्रायशः एतादृशमपि चिन्तयेत्, अहं प्रथमं यथा सर्वेभ्यः अहं मधुरं स्थापयामि तद्वत् एव अहम् अत्रापि मधुरं स्थापयामि, अन्तः गत्वा पूरिकाम् आनीय मधुरं निष्कास्य पूरिकां स्थापयित्वा वितरणं करोमि इति चिन्तयति चेत्, तथा चिन्तयित्वा स्थालिकायां मधुरं स्थापयित्वा पार्श्वे स्थापयित्वा अन्तः गच्छति इति चिन्तयामः. तदानीं तत्र अन्यः वितारकः तत्र आगत्य पश्यति चेत् ओ एषा स्थालिका पूर्णा अस्ति इति चिन्तयित्वा स्थालिकायाः वितरणं कुर्यात् खलु, परन्तु सः दोषः एव. तथा मा भूत् इति कारणेन तत्र रिक्तस्थानं स्थाप्यते पूर्वतनेन वितारकेन. किमर्थम् इति चेत् तत्र रिक्तस्थानं भवति चेत् अन्यः पश्यति चेत् तत्र ओ अत्र रिक्तमस्ति, अतः अत्र स्थालिकायाम् इतोपि कार्यमस्ति इति सः तां स्थालिकां न स्पृशति. तद्वदेव अत्रापि उकारः नैव भवति, तत् स्थानं रिक्तमेव भवति, अन्ते वकारः आगत्य तत् स्थानं पूरयति. किमर्थम् एतादृशं क्रियते इति चेत् एषः तु बहु सूक्ष्मः विषयः भवति. यदा उकारः तत्र भवति चेत्, उकारस्य निष्कासनं कृत्वा तत्र वकारः भवति चेत् तत्र लघुक्षणं यावत् वा तत्र वाक्यम् अथवा पदरूपं पूर्णम् अस्ति खलु. उकारः भवति, पुनः उकारस्य निष्कासने वकारः भवति इति चेत् लघुकालं यावत् वा तत्र उकारः तिष्ठति, तेन तत् रूपं पूर्णम् अस्ति इति चिन्तयित्वा केनापि तस्य रूपस्य प्रयोगः न करणीयः इति कारणेन तत्र उकारः नैव स्थाप्यते. अतः एव उकारस्य प्रसङ्गे
vakarah bhavati iti uchyate. So if there is a ukara first, then you remove ukara and place vakara. So by mistake also दोषवशात् वा तस्य उकारस्य प्रयोगः न करणीयः संहितायाम् इति कारणेन उकारः नैव स्थाप्यते तत्र. So even by mistake we should never think that this word is complete, so we will actually go and use that word like a madhu plus iti. That should never happen. Even the ukara can stay in the buddhi prasang, in the buddhi prakriya, the ukara can stay for a very short time. Even in that short time we shouldn't think that sentence is complete and we shouldn't actually utter that. So that's the reason the ukara is taken as empty place in the shastra. Okay, atha idanim. So it's all very sukshma shastra vishyas. If you are not able to get it, don't worry. But if you are able to get it, well and good. Astu atah madhviti iti rupam tatra siddhyati. Agre vadvadeshah, anantaram pitricha, anantaram rasya, anantaram lakritihi evam udaharanani bhavanti. Idanim अग्रे एतद् उदाहरणं पश्यन्तु. अत्र कथं प्रवर्तते इति वदन्तु. नदी प्लस इव. अत्र अस्य सूत्रस्य प्रसक्तिः अस्ति वा नास्ति वा? अत्र चाट् मध्ये प्रेषयन्ति वा? नदी प्लस इव. तत्र एकारः अस्ति प्लस् इकारः अस्ति. अत्र ईकारः इक्वर्णः, इकारः अच्वर्णः, अतः इक्वर्णः अचिपरे अस्ति. अतः ईकारस्य स्थाने यनादेशः भवति अनेन सूत्रेण. So it's exact match. अत्र भवद्भिः सर्वैः नो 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 इति उच्यते, परन्तु अत्र पश्यन्तु, अत्र सूत्रस्य नियमः अत्र भवति खलु. So we have the exact definition of what this sutram says. So ideally we should have ikarasya sthane yakarah bhavet तथा नद्यव इति एवं रूपं स्यात्. तद्वदेव अन्यद् उदाहरणमपि पश्यामः. गुरु प्लस् उपास्यः इत्यत्रापि उकारयोः संहिता अस्ति. पुनः उकारः अचिपरे वर्तते, अत्रापि इको यनादेशः भवितुमर्हति. तद्वदेव पितृ ऋणम् इत्यत्रापि ऋकारस्य अनादेशः भवितुमर्हति, यतः ऋकारः अचिपरे वर्तते. परन्तु एतत् स्मर्तव्यम्, इको एनचि इति एकं सूत्रं पठित्वा तत्र सर्वमपि अत्र इक् यनादेशकार्यमेव तत्र बोध्यते इति न. यनादेशकार्यस्य समाप्तिः कदा भवति इति चेत् सम्पूर्णसन्धिप्रकरणस्य अन्ते एव इको एनचि इत्यस्य कार्यं समाप्यते. तावत्पर्यन्तम् इदानीं पश्यामः चेत् नदी इव इत्यत्र इको एनचि इत्यस्य प्रसक्तिः अस्ति इत्येव स्वीकरणीयं. परन्तु यदा वयम् अग्रिमं सूत्रं वा अग्रिमप्रकरणेषु अथवा अग्रिमानि सूत्राणि वयं यदा पठामः तदानीं सवर्णदीर्घः इति सन्धिः अत्र अस्य सूत्रस्य अपवादत्वेन भवति. तेन तत्र भिन्ननियमः भवति. अतः एकं सूत्रं पठित्वा अत्र एतेन सूत्रेण सर्वं कार्यं साधितं भवति इति वयं चिन्तयितुं न शक्नुमः. अतः कदा इको एनचि इत्यस्य प्रक्रिया कदा समाप्यते इति चेत् यदा वयं सम्पूर्णं सन्धिप्रकरणं वयं पठामः तदानीमेव अवगच्छामः तत्र इको एनचि इति प्रवर्तते वा न वा इति. अतः इदानीम् अत्र न प्रवर्तते इति वयं जानीमः, यतः वयं पूर्वमेव वयं सन्धिं पठितवन्तः. अतः अत्र इको एनचि इति न प्रवर्तते इति ज्ञात्वा पार्श्वे स्थापयामः. यदा वयं तत्र सवर्णदीर्घसन्धिं वयं पठामः तदानीं सवर्णदीर्घसन्धिः अस्य सन्धेः अपवादत्वेन तत् कार्यं करोति. So this completes the इको एनचि, but remember not complete 100% of इको एनचि. At least whatever is needed as we need to know as a beginner, that is completed as part of इको एनचि. But I would say the इको एनचि itself will continue for next 2 more weeks with a few more complex sutrams. We'll complete that. We'll study them all completely. Then we'll close the इको एनचि. But the basic ones are already covered. By today's class, we covered all the basic इको एनचि concepts. So अद्यतन संक्षेपं वयं पश्यामः. वयं स्थाने अन्तरतमः इत्यनेन स्थानेन अन्तरतमः वर्णः तत्र आदेशः भवितुम् अर्हति यत्र स्थानप्रसङ्गः भवति तत्र. तद्वदेव इको एनचि वयं विस्तरेण दृष्टवन्तः.
तेषाम् अथवा तस्य उदाहरणानपि वयं दृष्टवन्तः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।